उमामहेश्वराभ्याम् नमः। ॐ सौरभेयम् महद्दिव्यम् पवित्रम् पुष्टिवर्धनम् स्नानायते मया दत्तम् गृहेष्वसुरसत्तमा। ॐ उमामहेश्वराभ्याम् नमः। क्षीरस्नानम् समर्पयामि। ॐ महास्वादुसमायुक्तम् प्रसिद्धम् परमाद्भुतम् स्नानायते मया दत्तम् दधीदम् गृह्यताम् शिव। ॐ श्री उमामहेश्वराभ्याम् नमः। दधिस्नानम् समर्पयामि। ॐ देवर्षीणाम् प्रियम् पुण्यम् पवित्रम् पुष्टिवर्धनम् स्नानायते मया दत्तम् गृहाणाज्यम् मनोहर। ॐ श्री उमामहेश्वराभ्याम् नमः। आज्यस्नानम् समर्पयामि। ॐ अनेकवृक्षनिचयः कुसुमोद्भूतमद्भुतम् स्नानायते मया दत्तम् मधुदेव गृहाण भो। ॐ श्री उमामहेश्वराभ्याम् नमः। मधुस्नानम् समर्पयामि। ॐ इक्षुखण्डसमुद्भूताः परास्वाद्यतराशुभा शर्करेयम् मया दत्ता स्नानार्थम् गृह्यताम् हर। ॐ श्री उमामहेश्वराभ्याम् नमः। शर्करास्नानम् समर्पयामि। ॐ नारिकेळफलोद्भूतम् पानीयम् पावनम् परम् स्नानायते मया दत्तम् शिवाप्रियगृहाण भो। ॐ श्री उमामहेश्वराभ्याम् नमः। फलोदकस्नानम् समर्पयामि। ॐ चन्दनागरुकर्पूरकस्तूरादिसुवासितम् गन्धोदकम् गृहाणत्वम् गङ्गाधर नमोऽस्तु ते। ॐ श्री उमामहेश्वराभ्याम् नमः। गन्धोदकस्नानम् समर्पयामि। ॐ जातीचम्पकपुन्नागमल्लिकापाटलैः शुभैः पुष्पैः सुवासितम् तोयम् स्नानार्थम् गृह्यताम् वर। ॐ श्री उमामहेश्वराभ्याम् नमः। पुष्पोदकस्नानम् समर्पयामि। ॐ गङ्गागोदावरीतोयैः सुवर्णकलशाहृतैः शुद्धोदकैर्देवदेवस्तपयामि सदाशिव। ॐ श्री उमामहेश्वराभ्याम् नमः। शुद्धोदकस्नानम् समर्पयामि।